श्रीमद् वाल्मीकि रामायणं अरण्यकाण्डं अष्टादशः सर्गः। रामः स्वस्य परिग्रहे हेतुम् उपन्यस्य शूर्पणखां प्रति लक्ष्मणेन परिग्रहं रोचयन् प्रैरयत्। तथा प्राप्ता लक्ष्मणोऽपि युक्त्या न्यवर्तयत्। ततः पुनश्च राममेत्य परिग्रहम् अभ्यर्थ्य वैदेही भक्षणोत् यतायास् तस्या रामचोदितो लक्ष्मणः कर्णनासं चिच्छेद। तेन रुदती सा करान्तिकमयात्। तां तु शूर्पणखां रामः कामपाशविपाशिताः स्वेच्छया श्लक्ष्णया वाचा स्मितपूर्वम् अताब्रवीत्। कृतदारोऽस्मि भवती भार्येयं दयिता मम। त्वद्विधानां तु नारीणां सुदुःखा सप्तपत्नया पत्नता अनुजस्त्वेष मे भ्राता शीलवान् प्रियदर्शनः। श्रीमान् कृतदारश्च लक्ष्मणो नाम वीर्यवान् अपूर्वीं भार्यया चार्ती तरुणः प्रियदर्शनः। अनुरूपश्च ते भर्ता रूपस्यास्य भविष्यति एनं भज विशालाक्षी भर्तारं भ्रातरं मम। असपत्ना वरारोह मेरुमर्कप्रभाव यथा इति रामेण सा प्रोक्ता राक्षसी काममोहिता। विसृज्य रामं सहसा ततो लक्ष्मणमब्रवीत् अस्य रूपस्य ते युक्ता भार्याहं वरवर्णिनी। मया सह सुखं सर्वान् दण्डकान् विचरिष्यसि। एवमुक्तस्तु सौमित्री राक्षस्या वाक्यकोविदः। ततः शूर्पणखीं स्मित्या लक्ष्मणो युक्तमब्रवीत् कथं दासस्य मे दासी भार्या भवितुमिच्छसि। सोऽहमार्येण परमान् भ्रात्रा कमलवर्णिनि समृद्धार्थस्य सिद्धार्था मुदिता मलवर्णिनि। आर्यस्य त्वं विशालाक्षी भार्या भव यवीयसि। एतां विरूपम ममसतीं करालां निर्ननोदरीं भार्यां वृद्धां परित्यज्य त्वामेवैष भजिष्यति। को हि रूपमिदं श्रेष्ठं संत्यज्य वरवर्णिनि। मानुषीषु वरारोहे कुर्याद्भावं विचक्षणः इति सा लक्ष्मणेनोक्ता कराला निर्नतोदरी। मन्यते तद्वचः सत्यं परिहासा विचक्षणा। सा रामं पर्णशालायामुपविष्टं परन्तपं सीतया सह दर्दर्शम् अब्रवीत् काममोहिता। इमां विरूपां असतीं करालां निर्नतोदरीं वृद्धां भार्याम् अवष्टभ्य न मां त्वं बहुमन्यसे। अद्ये मां भक्षयिष्यामि पश्य तस्य मानुषीं। त्वया सह चरिष्यामि निःस्वप्ना यथा सुखम् इत्युक्त्वा मृगशावाक्षी मलात सदृशे क्षणा अभ्यगच्छत् सुसंक्रुद्धा महोल्कारोहिणीमिव। तां मृत्युपाशाप्रतिमात्माम् अपत्नीम् अपतन्तीं महाबलः। निगृह्य रामः कुपितस्ततो लक्ष्मणमब्रवीत् क्रूरैरनार्यैः सौमित्रे परिहासः कथञ्चन। न कार्यः पश्य वैदेहीं कथञ्चित् सौम्य जीवतीम्। इमां विरूपम् असतीमामित् अतिमत्तां महोदरीं राक्षसीं पुरुषव्याघ्र विरूपयितुमर्हसि। इत्युक्तो लक्ष्मणस्तस्याः क्रुद्धे रामस्य पश्यतः। उद्धृत्य खड्गं चिच्छेद कर्णनासे महाबलः। निकृत्तकर्णनासा तु विस्वरं सा विनद्य च। यदा गतं
प्रतुर्द्रवद् घोरा शूर्पणखावनं साविरूपा महाघोरा राक्षसी शोणिते शोणितोक्षिता ननाद विविधान्नादान्यथा प्रावृषितो यतः विक्षरन्ति रुधिरं बहुधा घोरदर्शन प्रगृह्य बाहु गर्जन्ति प्रविवेश महावनं ततस्तु राक्षस सङ्गसंवृत्तं खरं जनस्थानगतं विरूपिता उपेत्य तं भ्रातरमु मुग्रतेजसं पपात भूमौ गगनाद्यता शनैः शनिः ततः स भार्यं भयमोहमूर्छिता सलक्ष्मणं राघवमागतं वनं विरूपणं चात्मनि शोणितोक्षिता शशंस सर्वं भगिनी स्वखरस्य सा इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे अष्टादशः सर्गः।